प्यारे भक्तों, हिंदू धर्म शास्त्रों में वैसे तो अनेकों मंत्र हैं जो आपको किसी न किसी रूप में लाभ प्रदान करते हैं, किंतु आज हम आपको एक ऐसा शक्तिशाली मंत्र सुनाने वाले हैं जो आपके जीवन के हर दुख को समाप्त करने के साथ ही आपके हर शत्रु का नाश पलक झपकते ही कर देगा। यह मंत्र देवी काली को समर्पित है। यदि आप देवी काली की प्रतिदिन पूजा करते हैं तो आपको इस मंत्र का जाप अवश्य रूप से करना है। यह मंत्र केवल एक बार जाप करने से आपके सभी शत्रुओं का नाश कर देगा, आपके परिवार में हर प्रकार के जादू टोने को समाप्त कर देगा, बच्चों पर किसी भी प्रकार का काला साया या कोई भी ऐसा दुख नहीं आएगा जिससे आपके बच्चे को परेशानी हो। घर में सदा ही सुख शांति बनी रहेगी, किसी भी प्रकार के कलेश आपके जीवन में नहीं आएंगे। किंतु यह सभी लाभ आपको तभी प्राप्त होंगे जब आप माँ काली के इस मंत्र का 108 बार अवश्य रूप से जाप करें। यदि किसी कारणवश ऐसा लगे कि मंत्र का जाप करने में असमर्थ हैं तो इसे केवल अपने मोबाइल में लगाकर सुने। ऐसा करने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमोऽस्यै। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद्। वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं। ॐ ऐं सर्वाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तथा कार्यस्मद् वैरिविनाशनं नमो सैं।